भारतीय दिगंबर जैन त्रियोग आश्रम में विराजमान हैं मूलनायक श्री 1008 आदिनाथ भगवान की अति मनोज्ञ एवं अतिशयकारी प्रतिमा। माना जाता है कि भगवान की इस पुण्य छवि के दर्शन मात्र से ही भक्तों के सभी कष्ट दूर हो जाते हैं और उनकी सभी मनोकामनाएं पूर्ण हो जाती हैं। यहाँ आने वाले दर्शनार्थियों के ठहरने के लिए सभी सुविधाओं से युक्त आवास की उत्तम व्यवस्था है। परम पूज्य स्थविराचार्य श्री 108 संभव सागर जी गुरुदेव एवं परम पूज्य बालाचार्य श्री 108 मोक्ष सागर जी महाराज के पावन सानिध्य एवं परम पूज्य गणनी आरिका श्री 105 पुनीत चैतन्य मती माता जी के मंगल निर्देशन में यहाँ प्रतिदिन भक्तामर बीजाक्षर मंत्रों के साथ होने वाली भगवान की अभिषेक शांति धारा में आप भी सम्मिलित होकर अपना कल्याण करें। निवेदक श्री भारतीय दिगंबर जैन त्रियोग आश्रम कमेटी, अधिष्ठाता श्री प्रदीप भैया, अध्यक्ष श्री नरेंद्र कुमार जैन गुड़गांव, कोषाध्यक्ष श्री पदम सेठी ठाणे मुंबई। ॐ ह्रीं श्रीं क्लीं ऐं रं वं मं हं सं तं पं वं वं मं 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 शं शं तं तं झं झं झीं झीं श्रीं श्रीं द्रां द्रां धीं धीं द्रावय द्रावय नमस्ते भगवते श्रीमते पवित्रता जलेन अभिषेक करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं रं वं मं हं सं तं पं वं वं मं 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 शं शं तं तं पं पं झं झं झीं झीं श्रीं श्रीं द्रां द्रां धीं धीं द्रावय द्रावय नमस्ते भगवते श्रीमते ॐ ह्रीं क्रों। अस्माकं सारी शांति धारा देखने वाले करने वाले सर्वभक्त जनाना मुनि आरिका श्रावक चतुर्विश संघर्ष मम पापं खंडै खंडै जय जय the the पच पच पाचय पाचय। ओम नमो रंजां ज्रीं श्रीं हं सं जं वपः क्षां श्रीं शं श्रीं शं शं षा श्रीं रां ह्रीं ह्रूं ह्रीं ह्रीं रं र द्रां द्रीं द्रावय द्रावय नमस्ते भगवते श्रीमते ठ ठ। अस्माकं श्रीरसु वृद्धिरसु तुष्टिरसु पुष्टिरसु शान्तिरसु कान्तिरसु कल्याणमस्तु स्वाहा। एवम् अस्माकं कार्यसिद्ध्यर्थं सर्वविघ्न निवारणार्थं श्रीमद्भगवतरथ सर्वज्ञ परमेश्वरी परम पवित्रा नमो नमः। अस्माकं श्री शान्तिभट्टारक पादपद्म प्रसाद सद्धर्म श्री मलय आरोग्येश्वर अभिवृद्धिरस्तु स्वशिष्य परिशिष्य वर्ग प्रसिद्धन्तु न। ओम नमरते भगवते श्रीमते श्री आदिनाथ तीर्थंकर पद्मप्रभु उपासनाथ महाभिषामी चतुर्थी तीर्थंकर जिनेन्द्राय नमो नमः। ओम नमरते भगवते प्रक्षणास्य दोषकल्मषाय दिव्य तेजमूर्ति श्री शांतिनाथाय शांतिकराय सर्व विघ्न प्रणाशनाय सर्व रोग अपमृत्यु विनाशनाय सर्व परक शूद्रोपद विनाशनाय सर्वारिष्ट शांतिकराय ओम ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रा अस्य नमः। अस्माकं सर्वसेवकानां मम सर्वविघ्नोपद शान्तिं गुरु गुरु तुष्टिं पुष्टिं गुरु गुरु स्वाहा। अस्माकं अतिकामं रतिकामं बलिकामं कदम्बाभैरां अग्निवैभयां सशत्रुविघ्नां सर्वोपसर्गां सर्वविघ्नां सराजभयां सचोदुष्टभयां सर्वसर्पवृषकस्यादिभयां सर्वग्रहभयां सदोषवादिडाम्रां सर्वपरशत्रुं सर्वपत्रा सर्वपरमन्त्रां सर्वात्मघातपरघातां ससुरोगं कुष्ठिरोगां सर्वक्षिरोगं शिरोरोगां सजरोगां सनरमारीं सर्वगजशगोमयशजमारीं सर्वशस्यधान्यवृक्षलतागुल्मपत्रपुष्पफलमारीं सर्वाशमारीं सर्वकुरुवितासाकिं डाकिनी भयानी सर्ववेदनीयां सर्वमोहनीयां सर्वासमारीम् अस्माकम् अशुभकर्मजनित दुःखानि दुष्टजनकृतानि मन्त्रतन्त्रदृष्टि मुष्टिछल से दोषान् सर्वदुष्टदेव दानवीर नर नारी सिंह योगिनिकृत दोषान् सर्व अष्टकुलनागजनित विषभयानि सर्वसार्वजंग वृषिक सर्वाधिकृत दोषान् सर्वस्यांश पदाधिकृत दोषान् परशुतकृत मानचटन विदेशन मोहन वशीकरणाधिकृत दोषान्। ॐ ह्रीं अश्मभयं चक्र विक्रम सत्यतेजोबलेश्वरी शान्ति सर्वजीवानन्दनां सर्वजनानन्दनां सर्वभव्यानन्दनां सर्वगोकुलानन्दनां सर्वराजानन्दनां सर्वग्रामनगर केटकरवटमठ द्रोणमुख शौजानन्दनां सर्वानन्दनां यशुकं त्रिषु लोकेषु व्याधिवशनवर्जितम् अभयं क्षेमारोग्यं स्वस्तिरस्तु विद्यतेषु शान्तिरस्तु क्षेमस्तु जयोस्तु नितमारोग्यमस्तु अस्माकं तुष्टिरस्तु पुष्टिरस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुलगतधनादि सदा सन्तु सद्धर्म श्री बलाय आरोग्येश्वर अभिवृद्धिरस्तु। ओम ह्रीं नमः उषानाथ विदय नमः सर्वशेखानां सर्वशान्तिं तुष्टिं सर्वकार्यसिद्धिं च कुरु कुरु स्वाहा। ओम ह्रीं श्री पार्श्वनाथाय धनद पद्माति सहित ठमलर्यं स्मां स्मै स्मो स्मै स्मो स्म कलिकुंड दंड स्वामी नतुल बलवीर प्रेकमय शांतिदार देखने वाले करने वाले सर्वभक्त जन मुनि हरिका श्राव चतुर्विश संघर्ष श्री प्रतिवर्ष आकांक्षा दीपा मुनिक नीलिम कर सपरिवार सर्वविघ्न शांत्यतां कमल टोंग्या सर्वविघ्न शांत्यतां जितो राजेंद्र परिवार जगदीश मधु परिवार सर्वविघ्न शांत्यतां रंजना गुलाबचंद्र परिवार संतोष। सा हेमा स परिवार सविघ्न शान्त्यतां सरिता सल्ला कुसुम किरण स परिवार राकेश बबी यश पूर्वी सर्वविघ्न शान्त्यतां ललिता शेट्टी संतोष शेट्टी स परिवार पुष्पा शेट्टी सर्वविघ्न शान्त्यतां सर्वविघ्न स प्रियंका सर्वविघ्न प्रियंका गर्भरक्षा प्राप्त्यतां सपना सोनम पुनम सरोज स पवन सर्वविघ्न शान्त्यतां वीणा छिंदवारा स परिवार सर्व बीना वीरेंद्र स देवेश सर्व स्मिताय सर्वविघ्न शान्तिकाय सर्वविघ्न शान्त्यतां ममता महेंद्र स परिवार रवि दीमापुर स महावीर दीमापुर स परिवार पायल दीमापुर स परिवार सर्वविघ्न शान्त्यतां सर्वविघ्न राहुल हार्दिक स परिवार शान्त्यतां समर्थ वीरेंद्र स परिवार शांतु कुमार सर्वविघ्न शान्त्यतां सर्व कविता सर्वविघ्न शान्त्यतां ममता त्रियोगशानि सर्वविघ्न शान्त्यतां सर्व मुकेश निकुंज अलकेश उमेश स परिवार सर्वविघ्न शान्त्यतां कमला देवी कल्पना मनीषा महेंद्र चेतना नेहा अंकुर निशी कमला सबलावत भवरी देवी भवरी लाला अजित संगीता अंकिता बगड़ा विजयनगर अशोक सुषमा आशीष ज्योति हर्षित भूमिका सोगानी जयपुर अमिता अभिषेक लक्ष्मी कलकत्ता संतोषी नूतन जी बांसवाड़ा से परिसर मंजू अजय रोही जैन दिल्ली से परिसर मगनचंद कल्पना कपिल अलवर से परिसर सुभाष जी माया तरुण विनीता काशीलाल बंगवासी हावड़ा से परिसर सुशील जी गाजियाबाद विमल कुमार रेणु राजकुमार नमिता मनोज सुनीता सुशील वंदा कमला टोंगिया पुष्पा टोंगिया विनीता आकाश अंकिता संजीदा अंकिता दक्ष कविता दिल्ली से परिसर राकेश बबी यश पूर्वी से परिवार श्री पवन रेखा मनोज श्वेता मनीष मयूर मुकेश प्रियंका निवेदा अरुणा दक्ष मनक सफल पया लोहाड़िया परिवार छिंदवाड़ा से श्रीमती प्रेमलता विवेक विशाल मुदिता पूनम रीति मौली प्रियंका वज्ञास पाटोती परिवार छिंदवाड़ा से परिवार से रेणुका से परिवार विघ्न शान्त्यतां सोनिया गर्भरक्षा प्राप्त्यर्थं सर्वविघ्न निवारतां सर्वकार्य सिद्ध्यताम् अस्माकं सर्वेषां सर्वविघ्न निवारतां सपना पांड्या से परिवार सपना सर्वविघ्न शान्त्यर्थं सर्वविघ्न सर्वविघ्न हीरो आनंद से परिवार विघ्न शान्त्यर्थं सर्वसेवकानां सर्व मम त्रियोगाशां संभव सकल पूर्णतया आरोग्य प्राप्त मनोज से सर्वविघ्न पदमचंद्र सर्वविघ्न मनीषा विवेक से सर्व विवेक से परिवार विघ्न शान्त्यतां मम त्रियोगाशां विविध विधान निर्विघ्न निजन बल निजन बल सर्व विघ्न निवारतां सर्वकार्य सिद्धिं च कुरु कुरु सर्व शाकिन्यादि भयोशं कुरु कुरु आत्मविद्यां वृक्ष परविद्यां छिन्न छिन्न भिन्न भिन्न रोम फट् स्वाहा ॐ ह्रीं श्रीं श्रीं हं साणं हर्यन्ताणं नमः सिद्धाणं नमः हर्यं जानमलेशवशाणम् ॐ ह्रीं श्रीं क्लीं श्री आदिनाथ जिनेन्द्रेभ्यो नमो नमः स्वाहा। ॐ ह्रीं श्रीं श्री शान्तिनाथ जगत्शान्तिकराय अस्माकं सर्वविघ्न शान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं कमठभुजिता श्री पार्श्वनाथ जिनेन्द्रेभ्यो नमो नमः स्वाहा। सर्वसेवकानां सर्वशान्तिं तुष्टिं पुष्टिम् आरोग्यवृद्धिं सर्वकार्यसिद्धिं च कुरु कुरु। ॐ ह्रां ह्रीं श्रीं श्रीं ह्रीं ह्रीं ह्रौं ह्रा अस्य अस्य समदर्शन ज्ञानचारितभ्यो ह्रीं नमः सदा स्वाहा। सम्पूजकानां प्रतिपालकानां यतीन्द्रसामान्यतपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञः करोतु शान्तिं भगवान् जिनेन्द्र। ओम ह्रीं ह्रूं आचार्य श्री समस्त बालाचार्य मुनि मोक्ष समय सागर महाराज समस्त साधु संघ के चरणों में 12 नमस्कार जल फलादि हरिकम निर्पामिते स्वाहा। चलते आगम कहता है कि साधु हैं, साधु क्षमा से शोभा देता है। जो साधु हैं यदि क्रोध करता है, मान माया करता है तो वो शोभा के पात्र नहीं माना जाता है। साधु क्षमा से शोभा देता है, श्रावक दया से शोभा देता है, स्त्री शील से शोभा देती है, बालक संस्कार से शोभा देता है, द्रव्य है तो दान से शोभा माना जाता है, और हमारे पास में विद्या है तो विवेक और विनय से शोभा देता है। ये हमारे जीवन में आना चाहिए। साधु है तो क्षमा से शोभा देता है। हर समय कोई भी प्रतिकूलता आए फिर भी अपने जीवन में क्षमता और क्षमा को धारण करने वाला साधु ही आगे कर्म निर्जरा करके जो साधु बने उसका सफलता को प्राप्त कर सकता है। इसलिए बोला क्षमा वीरस्य भूषणम। वीरों का आभूषण क्या है? क्षमा है। तो हमारे आज दिगंबर संत वीरों के समान है, इसलिए साधु को हमेशा क्षमा गुण धारण करना चाहिए। श्रावक है तो उसके जीवन में दया होनी चाहिए, दया मूलो धम्म। श्रावक है तो प्रत्येक प्राणी के प्रति दया भाव होना चाहिए, तो वो श्रावक श्रावक कहने के लायक है। नहीं तो नाम मात्र का श्रावक जो हिंसा में ही प्रवृत्ति करता रहता है, हमेशा कषाय में, 5 इंद्रिय विषय भोगों में, और जीव दया नहीं है, और बाहर का होटल बाजार खाना, बिस्लरी वाटर पीना और जमीकंद खाना, जीव दया कहाँ है? और हम बोलते हैं हम श्रावक हैं। श्राव माने श्रद्धावान, विवाह माने विवेकवान, का माने क्रियावान। ऐसी क्रिया होनी चाहिए, विवेक होना चाहिए, श्रद्धा होनी चाहिए। जो जिनेंद्र भगवान की देशना है उसको अपने जीवन में अंगीकार करना चाहिए। तो श्रावक दया से शोभा देता है।